अभिवादये अहमस्मि गवीषद् द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखवार्ताः। अद्य अपराह्णे 12:00 लोकसभायाम् उपस्थापितं भवेत् वक्फ संशोधन विधेयकं। प्रायः 8 होरावधिकी भवेत् चर्चा। सर्वैः प्रमुखदलैः स्वसांसदेभ्यः प्रकाशिता सूचना। विपक्षः तावत् संशोधनमेतत् असंवैधानिकं सूचयति। त्रिभुवन सहकारी विश्वविद्यालय वायुयान वस्तुषु हितसंरक्षण इत्येताभ्यां विधेयकाभ्यां संसदः अनुमतिः। राज्यसभायाम् अभ्युपगतं महत्वपूर्ण विधेयकद्वयम्। मार्च मासे वस्तुसेवाकर संग्रहे प्रतिशतं 9.9 वृद्धिः। यूपीआई तंत्रांशेन धनव्यवहारः प्रतिशतं 13.5 समेध्य प्रायः 25 लक्ष कोटि रूप्यकात्मकः संवृत्तः। छत्तीसगढ़ राज्ये बहुचर्चितं महादेव बेटिंग इति तंत्रांशमाधृत्य केन्द्रीयान्वीक्षण विभागेन पञ्जीकृता प्राथमिकी। पूर्व मुख्यमन्त्रिणं भूपेश बघेलं समेत्य 21 जनाः आरोपित्वेन ख्यापिताः। राज्य प्रशासनेन उक्तम् अन्वीक्षण विभागः एव यथायोग्यं कुर्यात् विधिसंवलितं कार्याचरणम्। संयुक्त राज्य अमेरिका देशे अद्य प्रभृति प्रमुख व्यापार सहकर्तृषु देशेषु प्रवर्तयेत् वाणिज्य शुल्कम्। राष्ट्रपतिः ट्रम्प इत्यसौ अद्य कुर्यात् घोषणम्। संसदः अर्थसंकल्पसत्रस्य द्वितीयचरणस्य अन्तिमे सप्ताहे प्रशासनम् अनेकेषां महत्वपूर्णानां विधायिकार्याणां सम्पादने संलग्नमस्ति। तावत् अद्य लोकसभायां संयुक्तसमितिपक्षतः प्रस्तुतं प्रतिवेदनानुसारम् ऐषमः वक्फ संशोधनविधेयकं विचाराय अभ्युपगमनाय च उपस्थापितं भवेत्। सममेव लोकसभायां मुसल्मान् वक्फ विधेयकम् अपि विचाराय अभ्युपगमनाय च प्रस्तुतं स्यात्। उक्तं विधेयकद्वयमपि अल्पसंख्यककार्यमन्त्री किरेन रिजिजुः प्रस्तुतं कुर्यात्। तावत् लोकसभायाम् अद्य बैंक विधिसंशोधनविधेयके राज्यसभातः कृते संशोधने विचारः समाचरितः स्यात्। एतदतिरिच्य लोकसभायाम् अद्य गृहमन्त्री अमितशाहः मणिपुरराज्ये संविधानस्य विशिष्टानुच्छेदस्य अन्तर्गतं राष्ट्रपतिपक्षतः प्रकाशितायाः घोषणायाः अनुमोदनपरां सूचनां प्रकाशयेत् इति। तावत् अद्य वक्फ संशोधन विधेयकं लोकसभायाम् उपस्थापितं भवेत्। केन्द्रीयाल्पसंख्यकप्रकरणेषु राज्यमन्त्री जॉर्ज कुरियन इत्यसौ उक्तवान् यत् प्रत्येकं वर्गः वक्फ संशोधन विधेयकस्य समर्थनं कुर्वन् अस्ति। जॉर्ज कुरियन इत्येषः उक्तवान् यत् केरल कैथोलिक बिशप काउन्सिलिंग इति संघटनस्य समर्थनस्य अनन्तरं कैथोलिक बिशप्स कॉन्फरेंस ऑफ इंडिया इत्यनेन संघटनेन अपि विधेयकस्य मुक्तकण्ठेन समर्थनं कृतम् अस्ति इति। Previously, Bishop Council of Kerala, they supported this bill. Now the CBCI, they came out openly and requesting the all MPs in India to support this bill. All the communities that previously we have seen that this leaders of Muslim community, they were supporting especially poor people. Now one by one, this we can see that Catholic Bishop Conference of India they are coming out. That means people of India supporting. One by one they are coming up and supporting, and they are requesting the MPs to support openly. It never happened. The people of India accept the vision of Prime Minister Modi ji. तत्रैव उच्चसदने लोकसभातः संशोधनं कृत्वा प्राप्तं बॉयलर इति विधेयकम् उपस्थापितं स्यात्। एतद् विधेयकं वाणिज्योद्योगमन्त्री पीयूष गोयलः उपस्थापयेत्। एतेन सममेव राज्यसभायाम् अन्यानि अपि महत्वपूर्णानि विधेयकानि अद्य उपस्थापितानि भवेयुः। अवधेयं यत् गतदिने राज्यसभातः महत्वपूर्णं त्रिभुवन सहकारी विश्वविद्यालय वायुयान वस्तु हितसंरक्षण विधेयकद्वयमपि पारितं गतम्। महादेव बेटिंग इति वंचना प्रकरणे कांग्रेस नेता अथ छत्तीसगढ़ राज्यस्य पूर्व मुख्यमन्त्रिणः भूपेश बघेलस्य समस्याः कथमपि न्यूनाः न जायन्ते। केन्द्रीयान्वीक्षण विभागेन एतस्मिन् प्रकरणे प्राथमिकी पञ्जीकृता अस्ति।
प्राथमिक्यां भूपेश बघेलः आरोपित्वेन ख्यापितः अस्ति। महादेव बैटिंग इति तन्त्रांशप्रकरणे केन्द्रीयान्वीक्षण विभागेन पूर्वमुख्यमन्त्रिणं भूपेश बघेलं समेत्य 21 जनाः आरोपित्वेन ख्यापिताः सन्ति। राज्यप्रशासनेन तावत् उक्तं यत् अन्वीक्षण विभागः एव यथायोग्यं विधिसंवलितं कार्याचरणं कुर्यात् इति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः उक्तवती यत् देशस्य अर्थतन्त्रस्य दृढीकरणे भारतीय रिजर्व बैंकस्य उल्लेखनीयं योगदानमस्ति। राष्ट्रपतिवर्या भारतीय रिजर्व बैंकस्य 90तमवर्षपूर्तिम् उपलक्ष्य मुम्बईनगरे आयोजितं कार्यक्रमं सम्बोधयति स्म। स्वीये सम्बोधनक्रमे राष्ट्रपतिपदासीनया कथितं यत् गतेषु 90 वर्षेषु भारतीय रिजर्व बैंकस्य कार्यजातं प्रशासनदृष्टिकोणानुरूपम् अथ नीत्यनुरूपम् अवर्तत। भारतीय रिजर्व बैंकेन देशस्य धनादानप्रदानव्यवस्था आधुनिकीकृता अस्ति, येन भारतम् आंकिकीयरीत्या धनादानप्रदानदिशि महत्त्वपूर्णां भूमिकां निभालयति। The RBI has not only evolved with the changing times, but has been a key architect of India's financial transformation. From containing inflation and strengthening financial inclusion to maintaining monetary stability and enabling robust economic growth, its role has been fundamental in shaping the nation's economic destiny. The RBI's remarkable journey over the past 90 years has been closely aligned with the vision and policies of the government. This enduring partnership has been essential in navigating complex economic transitions, implementing critical financial reforms, and maintaining macroeconomic stability. चिली गणराज्यस्य राष्ट्रपतिः गैब्रिएल बोरिक फोंट इत्येषः गतदिने राष्ट्रपतिभवने राष्ट्रपतिपदासीनां द्रौपदी मुर्मु वर्यां मिलितवान्। अत्रान्तरे गैब्रिएल बोरिक इत्येतस्य सम्मानने राष्ट्रपतिभवने भोजस्य अपि आयोजनं समाचरितम्। अवधेयं यत् लैटिन संयुक्तराज्य अमेरिका क्षेत्रे चिली इति गणराज्यं भारतस्य महत्त्वपूर्णसहभागित्वेन अस्ति। मेलनावधौ राष्ट्राध्यक्षद्वयमपि पारस्परिकसहयोगसंवर्धनाय बलं प्रदत्तवत्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अथ चिली राष्ट्रपतेः गैब्रिएल बोरिक फोंट इत्येतस्य उपस्थित्यां प्रतिनिधिमण्डलस्तरीया वार्ता गतदिने समाचरिता। वार्ताक्रमे पारस्परिकहितसम्बद्धेषु अनेकेषु प्रकरणेषु तत्र विचारः अभवत्। एतदनु भारत चिली गणराज्ययोः मिथः सांस्कृतिकादानप्रदानम् आपत्प्रबन्धनादिकं समेत्य अन्येषु अपि महत्त्वपूर्णेषु क्षेत्रेषु सहमतिः सञ्जाता। देशद्वयमपि वैश्विकसङ्घर्षकाले शान्तिसहयोगम् अवलम्ब्य आशान्वितम् अस्ति। प्रधानमन्त्री नरेन्द्र मोदी तत्र उक्तवान् यत् आंकिकीय सार्वजनिकावसंरचना, नवीकरणोर्जा, रेल, अन्तरिक्षादिषु क्षेत्रेषु भारतं स्वीयम् अनुभवं चिली गणराज्येन समं संविभाजयितुं सज्जम् अस्ति। देशे वस्तुसेवाकरसंग्रहे वृद्धिः समङ्किता। एतदनु मार्चमासे वस्तुसेवाकरसंग्रहे वृद्धिः दृष्टिङ्गता। मार्चमासे वस्तुसेवाकरसंग्रहः 9.9% समेध्य प्रायः 2 लक्षकोटिमितः प्राप्तः। तावत् गतवर्षे एतस्मिन्नेव मासे वस्तुसेवाकरसंग्रहः अल्पः समङ्कितः आसीत्। चिली गणराज्यस्य राष्ट्रपतिः गैब्रिएल बोरिक फोंट इत्यसौ प्रधानमन्त्रिणः नरेन्द्रमोदिनः निमन्त्रणे प्रथमवारं भारतस्य राजकीययात्रायाम् अस्ति। विदेशमन्त्रालयीयः पूर्वसचिवः पी कुमारन् इत्यसौ उक्तवान् एषा हि यात्रा देशयोः मिथः परस्परं सहयोगसंवर्धनक्रमे सहयोगिनी स्यात् इति। विदेशमन्त्रालयीयः पूर्वसचिवः पी कुमारन् इत्येतदपि संसूचितवान् यत् चिली गणराज्यं संयुक्तराष्ट्रसुरक्षापरिषदि भारतस्य स्थायित्वं समर्थयति, अथ च एतदर्थं चिली गणराज्यं सर्वथा प्रयासरतं भवति। अनेकत्वे अपि एकत्वदृष्टिस्थापनार्थं भाषासंसारः अपि प्रमुखस्थानं भजते। संस्कृततमिलभाषयोः अपि समा स्थितिः।
तावदेतस्मिन् सन्दर्भे समीक्षितुं शक्यते। अस्मदीयः सहयोगी डॉक्टर नारायणदत्तमिश्रः आचिरादेव वाराणसीस्थस्य सम्पूर्णानन्दसंस्कृतविश्वविद्यालयस्य संस्कृताचार्येण डॉक्टर के बिल्वेशशर्मणा सह एतद् विषयसम्बद्धम् एव लघुसंवादं साधितवान्। संस्कृत-तमिळ्-भाषयोः मध्ये अन्तः सम्बन्धः अस्ति। तावत् एतदर्थं व्याकरणं कथमपि न विस्मर्तुं शक्यते। तर्हि भाषाद्वये कथं व्याकरणं साम्यं धत्ते एतदर्थम् अत्र संवादं कुर्मः, लघुसंवादं साधयामः। तत्र सम्पूर्णानन्दसंस्कृतविश्वविद्यालये कश्चन दाक्षिणात्यः आचार्यः, यः व्याकरणे अपि धुरीणत्वं भजते, अथ नाम दक्षिणवर्ती भाषाः याः सन्ति, दक्षिणवर्तिन्यः याः भाषाः, तासामपि विज्ञत्वं भजते। कश्चन शब्दः अस्ति, यथा वणक्कं यथा भवता उक्तं, मन्ये एतस्य अर्थः स्वागतम् इति। नमस्कारः इति। तर्हि नमस्कारः इत्यपि उच्यते संस्कृते, परन्तु तत्र नमस्कारम् इति उच्यते। एतयोः स्वारस्यं किम्? तत्तु भाषा लिङ्गं तु लिङ्गम् तत् सर्वत्र लिङ्गम् अस्ति। लिङ्गं तु स्वकीयभाषाप्रान्त्यनुसारेण एव भवति इति कृत्वा तथा व्यवहारं कुर्वन्ति। अत एव स्वकीय पद्धतिर्भवति। भाषा तत् किञ्चित् कर्तव्यं खलु। कुतः स्वकीयभाषा इतरस्मात् भाषात्, अत एव ते नमस्कारम् इति प्रायः न वदन्ति, वडक्कम् इत्येव वदन्ति। इदानीन्तनैः कैश्चित् ब्रूयात् तथा। आन्ध्रीयास्तु तथा वदन्ति, नमस्कारम् इति वदन्ति। तेषां तु नमस्कारम् इति पदं नास्ति। एवम्, अस्तु, बहुशः धन्यवादः महोदय। तर्हि नाम भाषाद्वये भाषात्रये वा संस्कृतस्य नाम कियान् प्रभावः इति तत्र विशदितवान् अत्र महोदयः। अहं तावत् दृश्याङ्कनकारेण ललितेन सह नारायणदत्तमिश्रः, DD न्यूस्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।